दीर्घायुष्यप्रदायक महामृत्युञ्जयस्तोत्र श्रीगणेशाय नमः महा, अस्य श्रीमहामृत्युञ्जयस्तोत्रमन्त्रस्य मार्कण्डेयऋषिः अनुष्टुच्छन्दः मृत्युञ्जयो देवता गौरीशक्तिः सङ्कल्पोक्तफलावाप्तये जपे विनियोगः अत ध्यानं चन्द्रार्काग्निविलोचनं स्मितमुखं पद्मद्वयान्तः मुद्रापाशं मृगाक्षसत्र विलसत् पाणिं हि मां सुप्रभं कोतिन्दुप्रगलत् सुधाप्लुतनु हारादिभूषोज्ज्वलम् कान्तं विश्वविमोहनं पशुपतिं मृत्युञ्जयं भावयेत् ॐ रुद्रं पशुपतिं स्थानुं नीलकण्ठमुमापतिं नमामि शिरसा देवं खिन्नो मृत्युः करिष्यति नीलकण्ठं विरूपाक्षं निर्मलं निर्भयं प्रभुम् नमामि शिरसादेवं किन्नो मृत्युः करिष्यति कालकण्ठं कालमूर्तिं कालज्ञं कालनाशनं नमामि शिरसादेवं किन्नो मृत्युः करिष्यति वामदेवं महादेवं शङ्करं शूलपानिनं नमामि शिरसादेवं किन्नो मृत्युः करिष्यति देवदेवं जगन्नाथं देवीशं वृषभध्वजं नमामि शिरसादेवं किं नो मृत्युः करिष्यति गङ्गाधरं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसादेवं किं किन्नो मृत्युः करिष्यति भस्मधूलितसर्वाङ्गं नानाभरणभूषितं नमामि शिरसादेवं किं किन्नो मृत्युः करिष्यति आनन्दं परमानन्दं कैवल्यपदनायकं नमामि शिरसादेवं किं किन्नो मृत्युः करिष्यति स्वर्गापवर्गधातारं सृष्टिश्चित्यन्तकारणं नमामि शिरसादेवं किं किन्नो मृत्युः करिष्यति प्रलयस्थिति कर्तारो मारिकर्तारमीश्वरं नमामि शिरसा देवं किन्नो मृत्युः करिष्यति मार्कण्ड्यकृतं स्तोत्रं यः पठे शिवसन्निधौ तस्य नास्ति सत्यं सत्यं वदाम्यहं सत्यं सत्यं पुनः सत्यं सत्यमेतदिहोच्यते प्रथमं तु महादेवं द्वितीयं तु महेश्वरं तृतीयं शङ्करं देवं चतुर्थं वृषभध्वजं पञ्चमं शूलपाणिञ्च षष्ठं कामाग्निनाशनं सप्तमं देवदेवेशं श्रीकण्ठम् च तथाष्टमम् नवमीश्वरम् चैव दशमम् पार्वतीश्वरम् रुत्रमेकादशम् चैव द्वादशं शिवमेव च एतद्वादशनामानि त्रिसञ्ज्ञय्य पठेन्नरः ब्रह्मघ्नश्च कृतघ्नश्च भ्रूणः गुरुतल्पकः सुरापानञ्च च कृतघ्नश्च आततायी च मुच्यते बालस्य घातकश्चैव स्तौती च वृषवध्वजम् मुच्यते सर्वपापेभ्यः शिवलोकं स गच्छति श्रीमार्कण्ड्यपुराणे मार्कण्ड्यकृत अपमृत्युहरम् महामृत्युञ्जयस्तोत्रम् सम्पूर्णम्